स्वाहा। ॐ दक्षिणायै दिशे स्वाहा। ॐ अर्वाच्यै दिशे स्वाहा। ॐ प्रतीच्यै दिशे स्वाहा। ॐ अर्वाच्यै दिशे स्वाहा। ॐ उदीच्यै दिशे स्वाहा। ॐ अर्वाच्यै दिशे स्वाहा। ॐ ऊर्ध्वायै दिशे स्वाहा। అందరూ స్వాహ అని చెప్పండి, స్వాహ అన్నప్పుడు. ॐ दिशे स्वाहा। ॐ अद्भ्यः स्वाहा। ॐ वाभ्यः स्वाहा। ॐ उदकाय स्वाहा। ॐ तिष्ठन्तीभ्यः स्वाहा। इदं वरुणाय सवित्रे विष्णवे विश्वेभ्यो देवेभ्यो मरुद्भ्यः स्वर्गेभ्यः इदं नमः। ॐ अयास्याग्ने अस्य न विषस्तिभास्य सत्यमित्वमयासि अयानो यज्ञं वहास्ययानो देहि भेषजगं स्वाहा। రూపాయ వినతాబద్ధాయ విష్ణు భక్తి ప్రియాయ అమృత కలశ హస్తాయ బహుపరాక్రమాయ పక్షిరాజాయ సర్వవక్ర సర్వదోష సర్పదోష విష సర్ప వినాశనాయ స్వాహ స్వాహ. ఓం శ్రీ కారుణ్యాయ గరుడాయ, ఓం శ్రీ కారుణ్యాయ గరుడాయ వేదరూపాయ వినతాబద్ధాయ విష్ణు భక్తి ప్రియాయ అమృత కలశ హస్తాయ బహుపరాక్రమాయ పక్షిరాజాయ సర్వవక్ర సర్వదోష సర్పదోష విష సర్ప వినాశనాయ స్వాహ. ఓం.